रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। प्रियबान्धवाः, मर्यादापुरुषोत्तमः श्रीरामः सर्वस्य भारतीयस्य आद्यः आराध्यः। अस्माकं जीवितकाले अयोध्यायां श्रीराममन्दिरनिर्माणं तु परमभाग्यमेव। तदर्थं श्वासे श्वासे रोमसु धमनिषु च निष्कारणां रामप्रीतिं वहन्तः, निधिसमर्पणम् अपि कृतवन्तः कोटिशः भारतीयाः वयं सर्वेपि आस्तिकाः भारतवासिनः। श्रीराममन्दिरनिर्माणाय बहुधा सत्कार्याणि कुर्वन्तः सन्ति। वयं रामभक्ताः, संस्कृतज्ञाः, अस्माकं गृहे एव किं विशिष्टं कार्यं कर्तुं शक्नुमः इति प्रश्नस्य एकमेव योग्यम् उत्तरं नित्यं रामायणपारायणम्। एतादृशं पारायणं गृहे गृहे अपि प्रवर्तेत। अतः संस्कृतभारती गेहे गेहे रामायणम् इति महतीं योजनां सङ्कल्पितवती। एषा एकवर्षात्मिका नित्यपारायणयोजना, रामनवमीतः पारायणस्य शुभारम्भः। प्रतिदिनं सर्गद्वयं श्रद्धया पठनीयं तावदेव। पारायणात् पूर्वम् आदिमङ्गलम्, अन्ते च अन्त्यमङ्गलं च पठनीयम् इति क्रमः। प्रायः अर्धघण्टात्मकः कालः अपेक्षते। एषा व्यक्तिकेन्द्रिता योजना। उपदशाः जनाः वाट्साप् गणान् कृत्वा अपि पारायणम् आवर्षं सोत्साहं कर्तुं शक्ष्यन्ति। ये नित्यपारायणं कर्तुमिच्छन्ति ते कृपया अभ्यर्थनापत्रं पूरयन्तु। कविभावानां, धर्मसूक्ष्माणाम्, आर्षचिन्तनानां, रसस्वारस्यानां, प्रयोगवैचित्र्याणाञ्च निधिः श्रीमद् वाल्मीकिरामायणं। तत्तादृशं रामायणं प्रतिदिनं यदि वयं पठेम तर्हि निश्चयेन अस्माकं संस्कृतं मधुरं, सरलं, शुद्धं, सुन्दरञ्च भविष्यति। न केवलं तावता, बौद्धिक, नैतिक, आन्तरङ्गिक, आध्यात्मिकविकासाः स्वयमेव सेत्स्यन्ति। अस्माकम् ईदृशे जीवने हितं, मधुरम्, अवगमनयोग्यञ्च आध्यात्मिकपाथेयमपि अपेक्षितं खलु। अतः नित्यपारायणम्। अस्माकं गृहेषु दीपज्वालनं, रङ्गवल्लीविन्यासः, पूजा, व्रतम्, उपवासः, भजनं, सत्सङ्गः इव रामायणपारायणस्य अपि काचित् परम्परा भवतु। गृहे सौख्यं, शान्तिश्च भूयात्, समाजः समृद्धः भूयात्। पति रामचन्द्र की